शृणुयाम देवाः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टुभागं सस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वभगवते रुद्राय ॐ नमस्ते रुद्रमन्यवबुधोदैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यादैषु शिवदमा शिवं बभूवदेदनु शिवाशरव्यायातवदयानु रुद्रमृडया याते रुद्रशिवा तनूरघोर पापकाशिनी तया नस्तनुवास्यन्तमय गिरिशन्ताभिचाकसीः यामिषुं गिरिशन्तहस्ते विवर्ष्यस्तवे शिवां गिरित्रतां कुरुमाहिगंसि पुरुषं जगत् शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगं सुमना असद अभ्यवोचधधिवक्ता प्रथमो दैव्योऽभिषक् अहीगश्च सर्वाः जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणभुतभभृत्सु मङ्गलः ये चेमागं रुद्र अभितो दीक्षुश्रिता सहस्रशो वैशाखम् एलयीमहे वसर्पति नीलग्रीवो विलोहितः उदैनं अदुसन्तदुसन्नुदहार्यः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम केशवाय स्वाहा प्रगम ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अलोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः उपेन्द्राय नमः ओम हरे नमः ओम श्रीकृष्ण परब्रह्मणे नमः। आयान्तो श्री महागणपति पूजार्थं मम दुर्दक्षयकारकः करशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य देवमात्मानं च करिष्ये निर्विघ्नतसिद्ध्यर्थं गणपति पूजां करिष्ये। अर्घ्यं हस्तद्वये दत्तं चन्दनो क्षीरवासितं शवदुर्वाङ्कुरयुतं पुष्परत्नान्वितं मुदा अर्घ्यं समर्पयामि। आचम्यतां तोयमिदं वस्त्रपूतं सुगन्धितम् आनीतं यमुनागन्धतीर्थेभ्योऽतिप्रयत्नतः आचमनीयं समर्पयामि शुद्धाचमनीयं समर्पयामि। उद्वर्तनन्तवाङ्गेऽस्मिन् लेपयामि सुभक्तितः काश्मीरागरुकर्पूरामृगनाभिनिर्मितं स्नानार्थं जलमानीतं शीतमुष्णं यदा रुचिः स्नानं समर्पयामि। ओम मंगलम सद्गुरुभ्योस्तु तद्गुरुभ्योस्तु मंगलम आत्मसर्वगुरुभ्योस्तु नित्यश्रीर्नित्यमङ्गलम्। ओम मंगलम वेदवेद्याय मेघश्यामलमूर्तये पुंसामोहनरूपाय पुण्यश्लोकाय मंगलम्। ओम मंगलम भगवान् विष्णु मंगलम मधुसूदन मंगलम पुण्डरीकाक्ष मंगलम गरुडध्वज। ओम नित्याय निर्लज्जाय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मंगलम्। ओम मंगलम भगवान् शम्भो मंगलम वृषभध्वज मंगलम पार्वतीनाथ मंगलम भक्तवत्सल। ओम सर्वमंगलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते।
प्रजा मे गोपाय अमृतत्वाय जीवसे जातां जनिष्यमानां च अमृते सत्ये प्रतिष्ठिताम् अदर्वपितुं मे गोपाय रसमन्नमिहायुषे अदब्धायोऽसि तदनु अविशन्नपितुं कृणु सप्रदस्तवां मे गोपाय तेजसव्या सभासदः तानिन्द्रियावतत्कुरु सर्वमायुरुपासताम् अहे बुद्धिय मन्त्रम् मे गोपाय यमृषस्त्रैर्विदा विदुः ऋचिः सामानि यजुगंसि साहि श्रीरमृता सताम् ॐ शान्ति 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 మా పాప పుట్టిన రోజు మరపురాని పండగ రోజు కరిగిపోగా కలిసి మెలిసి మురిసే రోజు పాప పుట్టిన రోజు మరపురాని పండగ రోజు చదువులు చదివి పెద్దల మన్నన పొందాలి మా పాప పుట్టిన రోజు మరపురాని పండగ రోజు మనసులలోని చల్లదనాలు మనసులలో విరబూయాలి మల్లెలలోని చల్లదనాలు మనసులలో విరబూయాలి మా పాప పుట్టిన రోజు మరపురాని పండగ రోజు ఎవ్వరికి తలవంచకనే ఎన్నడు నిరాశ చెందకనే ఎవ్వరికి తలవంచకనే ఎన్నడు నిరాశ చెందకనే మా పాప పుట్టిన రోజు మరపురాని పండగ రోజు పాప పుట్టిన రోజు మరపురాని పండగ రోజు
ॐ